नमस्ते। सप्तककाराणां विषये वयं पठितवन्तः अस्माकं शिबिरेषु। सप्तककारः इति प्रसिद्धः। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम् इति प्रवेशपुस्तकेषु अपि वयं पूर्वतनपाठेषु वयं दृष्टवन्तः। अद्य कथम् इति प्रश्नपदस्य विषये अभ्यासं कुर्मः। कथम् अस्ति, वर्गः कथम् अस्ति, वर्गः सम्यक् अस्ति। चित्रं चित्रं कथम् अस्ति, चित्रं सम्यक् अस्ति। शाटिका शाटिका कथम् अस्ति, सामान्यतया महिलाः पृच्छन्ति एव, मम शाटिका कथम् अस्ति। शाटिका बहु सम्यक् अस्ति इति वयम् उत्तरं दद्मः। कथम्, अश्वः कथं धावति, अश्वः शीघ्रं धावति। कूर्मः मन्दं गच्छति, अश्वः एव धावति। अनन्तरम् इदानीं बालकः, लघुबालकः प्रातःकाले विद्यालयं गच्छति। बालकः, लघुबालकः तु विद्यालयं गन्तुं न इच्छति एव। अतः बालकः प्रातःकाले कथं विद्यालयं गच्छति, बालकः मन्दं गच्छति। सायङ्काले विद्यालयतः बालकः गृहं शीघ्रम् आगच्छति, कथं, मन्दं गच्छति, शीघ्रं गच्छति, शीघ्रं धावति। लघुबालिका शब्दं करोति। कथं शब्दं करोति, उच्चैः शब्दं करोति। अनन्तरं सीर्वाडि गोविन्दराजन् महोदय कथं गायति, उच्चैः गायति। केपी सुन्दराम्बाळ् उच्चैः गीतवती, उच्चैः। ज्येष्ठा माता कथं वदति, शनैः वदति। श्रोतुमेव न शक्नुमः, शनैः वदति। कथं वदति, शनैः वदति। कथं शब्दं करोति, शनैः शब्दं करोति। कथं शब्दं करोति, उच्चैः शब्दं करोति। मन्दिरे घण्टा भवति, वादयति चेत् शब्दं कथं करोति, उच्चैः करोति। गृहे अस्माकं जङ्गमदूरवाणी कथं शब्दं करोति, शनैः शब्दं करोति, उच्चैः शब्दं करोति, शनैः शब्दं करोति। प्रश्नवाक्यं कथं शब्दं करोति, कथं धावति, कथम् अस्ति इति प्रश्नः, तस्य उत्तरं। कथम् एकः प्रश्नवाक्यं, कथं गच्छति, कथम् अस्ति, कथं भवति। कार्यक्रमः कथम् आसीत्, अस्माकं संस्कृतभारत्याः कार्यक्रमः कथम् आसीत्, सम्यक् आसीत्, उत्तमम् आसीत्, कथम् आसीत्, उत्तमम् आसीत्। अन्य एकः विषयः अस्ति अत्र, लेखनविषये। वयं पूर्वं दृष्टवन्तः, यदा मकारः अस्ति, एकवाक्यं, वाक्ये पदानि भवन्ति। एकपदं पदान्ते मकारः अस्ति, मकारः इत्युक्ते इन्। तस्मात् परम् एक स्वर पदमस्ति, पदस्य आरम्भ अक्षरं स्वरः भवति चेत् तत्र मकारः मकारः एव भवति। मकारस्य स्थाने अनुस्वारः इति परिवर्तनं न भवति।
किन्तु मकारात् परे एक व्यञ्जनाक्षरं भवति चेत् मकारः अनुस्वारः भवति इति वयं दृष्टवन्तः। उदाहरणम् अहम् अत्र लिखामि, एक वैट् बोर्ड् स्वीकरोमि। बालकं आह्वयति। माता माता बालकम् आह्वयति। अत्र मकारः अस्ति। अनन्तरम् अन्य एकं वाक्यं पश्यामः। माता बालकं पृच्छति। बालकं पृच्छति। पृच्छति। अत्र माता बालकम् आह्वयति, एतत् शुद्धवाक्यम्, एतत् शुद्धम्। अत्र मकारात् परे एक व्यञ्जनमस्ति, अतः मकारस्य स्थाने अनुस्वारः भवति। बालकं पृच्छति, माता बालकं पृच्छति, अत्र माता बालकम् आह्वयति। एतत् वयं पूर्वमेव पठितवन्तः। भवन्तः द्रष्टुं शक्नुवन्ति वा अहं न जाने, किन्तु इतोपि बृहत् कथं करणीयम् एकवारं मध्ये स्थापयामि। अस्तु, भवतु। इदानीम् अन्य एकः विषयः। पदे एक अनुस्वारः अस्ति। इदानीम् अत्र बालकं पृच्छति, शुद्धमेव। इदानीम् एकस्मिन् पदे एक अनुस्वारः भवति। अनुस्वारात् परे एक वर्गीयव्यञ्जनं भवति चेत् अनुस्वारः वर्गीयव्यञ्जनस्य पञ्चमम् अक्षरं स्वीकरोति। उदाहरणार्थं शं करः कथं भवति इत्युक्ते प्रथमं शं करः भवति। केन कारणेन शं मकारात् परे एक व्यञ्जनम् अस्ति इति कारणात् मकारः अनुस्वारः भवति, शङ्करः। तदनन्तरं परे किम् अस्ति? अनुस्वारात् परे एक वर्गीयव्यञ्जनम् अस्ति। अतः इदानीं कीदृशपरिवर्तनं भवति इत्युक्ते श अनन्तरं करः, शङ्करः। का वर्गस्य अनुनासिकाक्षरं पञ्चमाक्षरम् इङ्, अतः अनुस्वारः इदानीम् इङ् भवति, शङ्करः, शङ्करः। अन्य एक उदाहरणं पश्यामः। अन्नतः अन्न एतद् अम्मु आरम्भे अम्मु भवतु, अम्मु भवतु, अम्मु तः। मकारात् परे एक व्यञ्जनम् अस्ति इति कारणात् मकारः किं भवति? अनुस्वारः भवति, अम्मु तः। पुनः इदानीम् अनुस्वारात् परे ता अक्षरमस्ति, तकारः अस्ति। तकारः अस्ति इति कारणात् किं भवति? अत्र अनुस्वारः
तकारस्य पञ्चम अक्षरं स्वीकरोति, अनुनासिकं स्वीकरोति, अनुनासिकं ता वर्गस्य अनुनासिक अक्षरम् इन्, अतः इदानीं किं भवति अन्त अस्ति। अनन्तरं अन्य संचिका, संचिका, संचिका परे एक अत्र मकारात् परे एक व्यञ्जनमस्ति, अतः मकारः किं भवति अनुस्वारः भवति, संचिका। इदानीं मकारात् अनुस्वारात् परे एक वर्गीय व्यञ्जनमस्ति च, च वर्गस्य पञ्चमाक्षरम् इञ्ज्, अतः इदानीं किं भवति अनुस्वारः इञ्ज् भवति। संचिका तादृशं शङ्करः, संचिका, गंगा बहु परिचितपदं, गम् गम् गा, तद् गंगा। गा का वर्गस्य अक्षरं गा तृतीय अक्षरम्, अतः तस्य पञ्चम अक्षरं किं भवति ङ् भवति, अतः गंगा, गंगा इति भवति। अतः नियमः कः, यदा एकस्मिन् पदे अनुस्वारात् परं वर्गीय व्यञ्जनं भवति चेत् अनुस्वारः तस्य वर्गस्य पञ्चम अक्षरं स्वीकरोति। अम्बा अम्बा भवति, अम्बा। अन्य एक उदाहरणम्, अम् बा, तद् पुनः अनुस्वारः अम् बा, बा पावर्गस्य पञ्चमाक्षरं मकारः, अतः पुनः इदानीं किं भवति अम् बा, अम्बा। स्पष्टं? यत्र पदे एक अनुस्वारः भवति, अनुस्वारात् परे वर्गीय व्यञ्जनम् आवश्यकम्, अन्य किमपि व्यञ्जनं वर्गीय व्यञ्जनं भवति चेत् तदा एव अनुस्वारः वर्गीय व्यञ्जनस्य पञ्चम अक्षरं स्वीकरोति, अनुस्वार अनुनासिक अक्षरं स्वीकरोति। इदानीम् एक सुभाषितमस्ति, सुभाषितं छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्ताय वृक्षाः सत्पुरुषा इव, वृक्षाः सत्पुरुषा इव, तिष्ठन्ति स्वयमातपे फलान्यपि परार्ताय वृक्षाः सत्पुरुषा इव। उत्तमम्, उत्तमं सुभाषितम्। अत्र सत्पुरुषः वृक्षः एव भवति, अतः वृक्षः किं करोति, स्वयं आतपे तिष्ठति, वृक्षः स्वयं आतपे तिष्ठति। इदानीं ग्रीष्मकालः, मध्याह्नसमये वयं बहिः गच्छामः चेत् वयं ज्ञातुं शक्नुमः, वृक्षः स्वयं आतपे तिष्ठति, किन्तु वृक्षस्य अधः किम् अस्ति, वृक्षस्य अधः छाया अस्ति, अतः छाया अस्ति चेत् तत्र शैत्यमस्ति, उष्णं तावत् न भवति, अतः वयं सुखेन तत्र उपविशामः। किन्तु
वृक्षः स्वयम् आतपे तिष्ठति तथापि अन्येषां कृते सहायं करोति तादृशमेव वृक्षाः फलानि यच्छन्ति एकैकवृक्षेपि बहूनि फलानि भवन्ति किन्तु वृक्षः फलं स्वयं अथवा फलानि स्वयं न खादति अन्येभ्यः ददाति तादृशमेव सज्जनाः स्वार्थे किमपि अर्जनं न कुर्वन्ति यत् तेषां समीपे सन्ति तेषाम् अधिकारे सन्ति तानि सर्वाणि परोपकारार्थं यच्छन्ति अतः सत्पुरुषाः वृक्षाः इव शोभन्ते इति अत्र श्लोकस्य अर्थः छायाम् अन्यस्य कुर्वन्ति छायां स्वयमातपे तिष्ठन्ति वृक्षाः स्वयमातपे तिष्ठन्ति फलान्यपि परार्थाय अन्येषां कृते एव वृक्षाः फलान्यपि परार्थाय वृक्षाः फलानि अपि परार्थाय एव यच्छन्ति सत्पुरुषाः इव सत्पुरुषाः ईदृशमेव कुर्वन्ति तादृशं वृक्षः भवति अतः वृक्षः एव सत्पुरुषः एव वृक्षः अस्तु इदानीं षष्ठः पाठः समाप्तः वयं सप्तमपाठं प्रति इदानीं न गच्छामः किञ्चित् पृष्ठभागे गच्छामः वयं केचन अंशान् त्यक्त्वा अत्र आगताः तानि कानि इत्युक्ते अत्र द्विवचनम् इति एक वैशिष्ट्यम् अस्ति संस्कृतभाषायाम् अन्यभाषायाम् अस्ति वा अहं न जाने कुत्रचित् भवितुमर्हति सामान्यतया भाषासु एकवचनम् अस्ति बहुवचनम् अस्ति किन्तु द्विवचनं बहु विरलः अधिकं न दृश्यते किन्तु संस्कृते द्विवचनस्य वैशिष्ट्यम् अस्ति किमर्थम् अस्माकं पूर्वजाः अथवा संस्कृतपण्डिताः किमर्थं द्विवचनम् आनीतवन्तः इत्युक्ते समाजे द्वित्वम् अस्ति विश्वे द्वित्वम् अस्ति प्रकाशः अस्ति अन्धकारः अस्ति अनन्तरं पुरुषः अस्ति महिला अस्ति पुल्लिङ्गे अस्ति स्त्रीलिङ्गे अस्ति अनन्तरं ज्ञानम् अस्ति अज्ञानम् अस्ति दिवा अस्ति नक्तम् अस्ति सर्वत्र उष्णम् अस्ति शैत्यम् अस्ति यत्र कुत्रापि गच्छतु एक द्वित्वं भवति एव अतः यदा विश्वे द्वित्वम् अस्ति तदा अस्माकं भाषामध्ये अपि द्वित्वं भवतु इति मत्वा द्विवचनम् आनीतवन्तः इदानीं वयं तद् पूर्वं त्यक्तवन्तः केन कारणेन इत्युक्ते प्रथमम् अस्माकं ज्ञानं परिचयः प्रथमवचने अनन्तरं बहुवचने भवतु सामान्यभाषासु सन्ति अतः तद् सुलभं भवति तदनन्तरं द्विवचनरूपाणि वयं पठामः इति अस्माकम् एकं चिन्तनं किन्तु पुस्तके सर्वं दत्तमस्ति किन्तु अस्माकं वर्गः भवति अस्माकं स्वातन्त्र्यम् अस्ति इति कारणात् वयं सर्वं त्यक्त्वा एकक्रमेण वयम् आगतवन्तः पुनः अत्र प्रवेशं कुर्मः तदा एकं पुनस्मरणमपि भवति इदानीं वयम् एकवचनं बहुवचनं ज्ञातवन्तः इति कारणात् द्विवचनरूपाणि बहु सुलभानि भवन्ति आरम्भे सर्वं बोधयामः चेत् किञ्चित् कष्टकरं भवितुम् अर्हति इति कारणात् वयं त्यक्तवन्तः इदानीं तत्र वयं प्रवेशं कुर्मः इदानीं वयं जानीमः नामपदानि भवन्ति क्रियापदानि भवन्ति क्रियापदानां मूलं धातुः नामपदानां मूलं प्रातिपदिकम् प्रातिपदिकस्य अन्त एव वयं वदामः शब्दान्तः इति अन्तः पदान्तः पदस्य अन्तः अथवा शब्दान्तः अकारान्तः शब्दः इति वदामः तस्य अर्थः कः प्रातिपदिकम् अकार मूलशब्दः अकारान्तः भवति प्रातिपदिकम् अकारान्तः भवति अनन्तरं वयं जानीमः एकैकनामपदे पुल्लिङ्गरूपाणि भवन्ति स्त्रीलिङ्गरूपाणि भवन्ति नपुंसकलिङ्गरूपाणि अपि भवन्ति अनन्तरं इदानीं पुनः पुल्लिङ्गरूपाणि स्वीकुर्मः चेत् तत्र अकारान्तपुल्लिङ्गरूपाणि अनन्तरम् इकारान्तपुल्लिङ्गरूपाणि
उकारान्त पुल्लिङ्गरूपाणि ऋकारान्त पुल्लिङ्गरूपाणि इति वयं दृष्टवन्तः। उदाहरणार्थं रामः अकारान्त पुल्लिङ्गपदम्, बालकः अकारान्त पुल्लिङ्गपदम्, श्रीनिवासः अकारान्त पुल्लिङ्गं। श्रीनिवास एव श्रीनिवासः इति भवति। श्रीनिवास प्रातिपदिकं, श्रीनिवास एव श्रीनिवासः भवति, श्रीनिवासाः भवति, श्रीनिवासे भवति, श्रीनिवासेषु श्रीनिवासस्य सर्वं। अतः इदानीं वयम् अत्रापि सप्तविभक्तयः सन्ति। वयं प्रथमाविभक्ति पठितवन्तः, द्वितीयाविभक्ति पठितवन्तः, तृतीयाविभक्ति पर्यन्तं वयं पठितवन्तः। अतः तावत्पर्यन्तं द्विवचनरूपाणि अपि वयं दृष्ट्वा अग्रे गच्छामः। प्रथमं प्रथमाविभक्ति। प्रथमाविभक्तिमध्ये अकारान्तपुल्लिङ्गे औ औ अन्ते श्रूयते। बालकः बालकौ, बालकः एकवचनं, बालकौ द्विवचनं, बालकाः बहुवचनम्। अकारान्तपुल्लिङ्गे द्विवचने अन्ते औ इति श्रूयते। बालकः बालकौ, अश्वः अश्वौ, युवकः युवकौ, ज्येष्ठः ज्येष्ठौ, समुद्रः समुद्रौ, पर्वतः पर्वतौ इति पदानि भवन्ति। तालः तालौ, दण्डः दण्डौ, स्यूतः स्यूतौ, कण्डोलः कण्डोलौ। अतः यत्र यत्र अकारान्त प्रातिपदिकं पुल्लिङ्गपदं भवति तत्र द्विवचनरूपम् औ इति अन्ते औ श्रूयते। अनन्तरम् अत्र इकारान्त अपि अस्ति। कविः, कविः पदमस्ति, मुनिः पदमस्ति, ऋषिः पदमस्ति। एकवचने कविः, द्विवचने कवि। तस्य इकारः दीर्घ ईकारः। कविः अस्ति, कविस्तः, कविस्तः, कविः वदति, कवि वदतः, कविः गायति, कवि गायतः इति द्विवचनरूपं भवति। अतः ह्रस्व इकारान्त पुल्लिङ्ग प्रातिपदिकानां द्विवचनरूपे अन्ते दीर्घ ई श्रूयते। कविः कवि, मुनिः मुनि, ऋषिः ऋषि। अनन्तरम् उकारान्त पुल्लिङ्ग पदानि। गुरुः, ह्रस्व गुरुः, गुरुः गुरु। यदा इकारान्तः दीर्घ ईकारान्तः भवति द्विवचने, तादृशं ह्रस्व उकारान्तः दीर्घ ऊ भवति, किन्तु तत्र विसर्गः न भवति। गुरुः गुरु, कविः कवि, कविः मध्ये ह्रस्व इकारः भवति, तदनन्तरं विसर्गः अपि भवति, किन्तु द्विवचने विसर्गः नास्ति। कविः कवि, गुरुः गुरु, गुरुः गुरु, गुरुः वदति, गुरु वदतः। उकारान्ते ह्रस्व उकारः दीर्घ ऊ भवति द्विवचने। अनन्तरम् अत्र ऋकारान्तपदमपि अस्ति पुल्लिङ्गे। पिता, पिता आकारान्त न, पिता पितृ प्रातिपदिकं, पितृ एव पिता इति रूपं स्वीकरोति प्रथमाविभक्ति एकवचने। अतः तत्र द्विवचने किं भवति? पिता पितरौ, औ औ आगच्छति, किन्तु पितरौ, पिता पितरौ, भ्राता भ्रातरौ, नेता नेतारौ इति रूपाणि भवन्ति। बालक पितरौ स्तः, पितरौ स्तः, भ्रातरौ गच्छतः, भ्राता भ्राता भ्रातरौ, भ्रातरौ गच्छतः, भ्रातरौ पठतः, भ्राता भ्रातरौ रूपं स्वीकरोति। अनन्तरं स्त्रीलिङ्गरूपाणि पश्यामः। स्त्रीलिङ्गे अधिकप्रसिद्धरूपाणि आकारान्तरूपाणि, अनन्तरम् ईकारान्त दीर्घ ईकारान्तरूपाणि। प्रथमम् आकारान्तरूपाणि वयं पश्यामः।
सीता आकार सीता सीते सीताः सीता आकारान्त सीता प्रथमाविभक्ति मध्ये एकवचनं द्विवचने सीते ये श्रूयते सीता सीते उमा उमे रमा रमे सालिका तालिके पत्रिका पत्रिके इति भवति स्थालिका अस्ति स्थालिके स्तः उमा वदति उमे वदतः उमा नृत्यति उमे नृत्यतः एक उमा अन्येक उमा यस् उमा पि उमा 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 उमे उमे नृत्यतः इति आकारान्ते द्विवचने ये श्रूयते अन्ते द्विवचने ये श्रूयते सीता सीते अनन्तरम् अत्र दीर्घ इ तद् दृष्ट्वा अनन्तरं ह्रस्व इ पर्यन्तम् अत्र आगच्छामः दीर्घ इ बहु दीर्घपदानि सन्ति पार्वती सरस्वती नदी तत्र किं भवति द्विवचने नदी नद्यौ द्यौ नद्यौ नदी नद्यौ पार्वती पार्वत्यौ यस् पार्वती पि पार्वती पार्वत्यौ गायत्री गायत्र्यौ पुत्री पुत्र्यौ इति रूपाणि कूपी कूप्यौ जलकूपी अस्ति जलकूप्यौ स्तः कूपी कूप्यौ अस्तघटी अस्ति अस्तघट्यौ स्तः घटी घट्यौ जंगमदूरवाणी जंगमदूरवाण्यौ द्विवचने औ औ श्रूयते ई दीर्घ ईकारान्तस्य पुनः ह्रस्व इकारान्तः अपि भवति स्त्रीलिङ्गे ह्रस्व इकारान्तः मतिः तत्र किं भवति मतिः मती पुल्लिङ्गवत् मतिः मती दीर्घं भवति यदा ह्रस्व इकारः दीर्घ ईकारः भवति यथा कविः कवी भवति तदा मतिः मती अनन्तरम् अत्रापि एक ह्रस्व उकारान्त स्त्रीलिङ्गपदं पदानि भवन्ति उदाहरणार्थं धेनुः धेनुः अपि ह्रस्व उकारः दीर्घः धेनुः धेनु धेनु तत्र विसर्गः न भवति धेनुः धेनु यथा अत्र गुरुः गुरुः भवति पुल्लिङ्गवत् धेनुः धेनु अनन्तरं स्त्रीलिङ्गे ऋकारपदानि सन्ति माता माता मातरौ मातरः पुल्लिङ्गवत् भवति माता मातरौ माता माता मातरौ बालकः मातरौ नमति मातरौ मातरौ स्तः माता अस्ति मातरौ स्तः स्वसा स्वसारौ स्वसृ स्वसा स्वसारौ इति रूपाणि भवन्ति अनन्तरम् अत्र नपुंसकलिङ्गपदानि नपुंसकलिङ्गपदानि मध्ये पुनः अकारान्त नपुंसकलिङ्गपदानि उदाहरणार्थं वनं वनं वने भवति वनम् अस्ति वने स्तः वनं वने मन्दिरं मन्दिरे भवनं भवने स्त्रीलिङ्ग आकारान्त स्त्रीलिङ्गवत् अत्र रूपम् एव भवति अकारान्त नपुंसकलिङ्गे समानरीत्या ये वनं वने मन्दिरं मन्दिरे भवनं भवने पुष्पं पुष्पे पत्रं पत्रे पात्रं पात्रे इति रूपम् अनन्तरं पुनः अत्र ह्रस्व इकारान्त नपुंसकलिङ्गं वारी अस्ति अत्र द्विवचने किं भवति वारिणी भवति नी दीर्घं भवति वारी अत्र वारी ह्रस्वम् अस्ति तत्र नी दीर्घ नी योजयतु वारी वारिणी इति रूपं भवति बहुवचने वारी वारिणी वारीणि बहुवचने सर्वदा अन्ते ह्रस्व इ एव ह्रस्व इ श्रूयते किन्तु द्विवचने अन्ते दीर्घ इ श्रूयते वारी वारिणी वारीणि बहुवचनं वारिणि द्विवचनं अनन्तरं तादृशम् उकारान्त नपुंसकलिङ्गपदानि सन्ति मधु अत्र मधुनी द्विवचने मधुनी दीर्घं
मधु मधुनी बहुवचने मधूनि मधु मधुनी मधूनि अत्र पुल्लिङ्गे एकरूपं स्वीकरोति गुरुः गुरु भवति अनन्तरं स्त्रीलिङ्गे धेनुः धेनुः भवति किन्तु अत्र मधु मधुनी भवति मधु मधुनी तत्र कविः कवी भवति मतिः मती भवति अत्र वारि वारिणी भवति ईदृशं कुत्र भेदः अस्ति इति वयं पश्यामः चेत् सुलभं भवति कष्टम् इति चिन्तयामः चेदेव कष्टं कष्टम् इति न चिन्तयामः एक टेम्प्लेट् अस्ति इदानीम् एकरूपं वयं जानीमः चेत् सहस्रपदानां परिचयं वयं प्राप्तवन्तः यदा स्यूतः स्यूतौ जानीमः चेत् स्यूतौ वृक्षौ अनन्तरम् अन्यताळौ दन्तकूच्छौ सर्वं वयं जानीमः एव कण्डोलौ शिलाकण्ठौ सुधाकण्ठौ पुल्लिङ्गरूपाणि अकारान्तपुल्लिङ्ग शुकौ अश्वौ गजौ सिंहौ बहु सुलभं समुद्रौ पर्वतौ पर्वतः पर्वतौ बहु सुलभं भवति तादृशमेव अत्र उमा भवति चेत् उमा उमे सीता सीते रमा रमे सारिका सारिके पत्रिका पत्रिके सान्द्रमुद्रिका सान्द्रमुद्रिके मापिका मापिके एकं कुत्र कष्टमस्ति एकं रूपं जानीमः चेत् बहूनां पदानां रूपपरिचयः भवति रूपज्ञानं भवति अनन्तरम् इदानीं वयं नाम प्रथमाविभक्तिमध्ये द्विवचनरूपाणि वयं दृष्टवन्तः तत्र एतदपि अस्ति सर्वनामपदानि अपि भवन्ति सः सा तत् एषः एषा एतत् कः का किम् इति अपि रूपाणि भवन्ति अनन्तरम् अहं वयम् अहम् आवां त्वं युवां यूयम् इति अपि सर्वनामपदानि भवन्ति तेषां विषये वयं अग्रिमवर्गे वयं पश्यामः नमस्ते सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः।